अथ श्रीबुद्धचरितं तृतीयसर्गः। ततः कदाचिन् मृदुषाद्बलानि मुष्कोकिलोन्नादितपादपानि शुश्रावपद्माकरमण्डितानि शैलेयगन्धीनि सकाननानि। श्रुत्वा ततः स्त्री जनवल्लभानां मनोज्जभावं पुरकाननानां बहिः प्रयाणाय चकार बुद्धिम् अन्तर्गृहे नागैवावरुद्धः। ततो नृपस्तस्य निशाम्यभावं पुत्राभिधानस्य मनोरथस्य स्नेहस्य लक्ष्म्या वयशाश्च योग्याम् आज्ञापयामास विहारयात्राम्। निवर्तयामास च राजमार्गात् सम्पातमार्तस्य पृथग् जनस्य मा भूत्कुमारः सुकुमारचित्तः संविघ्नचेत्ता इव मन्यमानः। प्रत्यङ्गहीनान्यकलेन्द्रियाश्च जीर्णातुरादीन् कृपणाश्च भिक्षून् ततः समुत्सार्य परेण साम्ना शोभां परां राजपथस्य चक्रुः। तथा कृते श्रीमतिराजमार्गे श्रीमान् विनीशानुचरः कुमारः प्रासादपृष्ठादवतीर्यकाले कृताभ्यनुज्यो नृपमभ्यगच्छत्। अथो नरेन्द्रः सुतमागताश्रुः शिरस्युपाघ्राहाय चिरं निरीक्ष्य गच्छेत्ति चाब्जापयति स्म वाचा स्नेहान्न चैनं मनसा मुमोच। ततः स जाम्बूनदभाण्डवृद्धिर्युक्तं चतुर्भिर्निभृतैस्तुरङ्गैः अक्लीबविद्युच्छुरिद्रश्मिधारं हिरण्मयं सन्दनमारुरोह। ततः प्रकीर्णोज्ज्वलपुष्पजालं विषक्तमाल्यं प्रचलत्पताकं मार्गं प्रपेदे सदृशानुयात्रश्चन्द्रः सनाक्षत्रैवान्तरिक्षम्। कौतूहलास्फीततरैश्च नेत्रैर्नीलोत्पलाभैः
रिवकीर्यमाणः शनैराजपथं जगाहे पौरैः समन्तादभिवीक्ष्यमाणः। धन्यवादः।